वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेषां स्वागतं व्याहरामि। मम नाम डॉक्टर CSSN मूर्ति अस्ति। अहं राजीव गांधी परिसरे व्याकरण विभागे आचार्यः अस्मि। पाठस्य मुख्यांशाः: परिभाषेन्दुशेखरे असिद्धं बहिरंगमन्तरंगे इति परिभाषामाश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः: परिभाषायाः अवतरणं, परनित्याभ्याम् अन्तरङ्गस्य बलवत्वे उदाहरणे, अन्तरङ्ग बहिरंग पदार्थ निर्वचनं, परिभाषायाम् अंगशब्देन कस्य ग्रहणम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। अस्य परिभाषेन्दुशेखर ग्रन्थस्य कर्ता अस्ति महावैयाकरणः नागेशभट्टः। अत्र ग्रन्थे 33 परिभाषाः विचारिताः। तत्र इतः पूर्वं 49 परिभाषाः व्याख्याताः। एषा परिभाषा अस्ति 50तमा अस्ति। अस्याः परिभाषायाः शास्त्रे महान् उपयोगः अस्ति। बहुषु स्थलेषु महाभाष्यादिषु अस्याः परिभाषायाः विचाराः सन्ति। बहुषु स्थलेषु अनया परिभाषया निर्णयः स्वीक्रियते। एवम् अस्याः परिभाषायाः शास्त्रे अत्यन्तं महत्त्वं विद्यते। परनित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति वैयाकरणानां सिद्धान्तः अस्ति। अष्टाध्याय्यां पठितेषु सूत्रेषु पूर्वसूत्रापेक्षया परसूत्रं प्रबलम् इति बोधयति। विप्रतिषेधे परं कार्यम् इति सूत्रम्। तत्र विप्रतिषेधो नाम तुल्यबलविरोधः। तुल्यबलविरोधे सति परं कार्यं भवति इति बोधयति इदं सूत्रम्। तदनन्तरं परशास्त्रापेक्षया नित्यशास्त्रस्य प्राबल्यम् अपि कृताकृतप्रसङ्गित्वात् प्राबल्यं बोध्यते। प्रकृते पूर्वसूत्रापेक्षया परसूत्रस्य प्राबल्यस्य किम् उदाहरणम् इति परिशीलयामश्चेत् वृक्षेभ्यः इति अत्र वृक्षेभ्यः इति वृक्षशब्दस्य चतुर्थी बहुवचनं। वृक्षभ्यस् इत्यवस्थायां सुपिच इति सूत्रेण दीर्घः प्राप्नोति। बहुवचने झल्येत् इति सूत्रेण एत्वञ्च प्राप्नोति। सुपिच इति सूत्रं पूर्वसूत्रमस्ति। बहुवचने झल्येत् इति सूत्रं परसूत्रमस्ति। अनयोः द्वयोः सूत्रयोः विभिन्नेषु स्थलेषु चारितार्थ्यमस्ति। तादृशयोः द्वयोः सूत्रयोः अत्र प्राप्तौ इदानीं विप्रतिषेधे परं कार्यम् इति सूत्रं पूर्वसूत्रापेक्षया सुपिच इति सूत्रापेक्षया परसूत्रं बहुवचने झल्येत् इति सूत्रं प्रबलं भवति इति बोधयति। तेन अत्र बहुवचने झल्येत् इत्यनेन एत्वे वृक्षेभ्यः इति रूपं सिद्ध्यति। एवमेव रामाः इत्यत्रापि तत्र रामशब्दस्य प्रथमा बहुवचने जस् प्रत्यये रामा जस् इति स्थिते जकारस्य चुटु इत्यनेन इत्संज्ञा भवति। रामा अस् इति स्थिते अतोगुणे इत्यनेन पररूपं प्राप्नोति। प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घश्च प्राप्नोति। तदानीं विप्रतिषेधे परं कार्यम् इति सूत्रेण अतोगुणे इति पररूपापेक्षया प्रथमयोः पूर्वसवर्णः इति सूत्रस्य परत्वात् प्रवृत्तिः भवति। तेन रामाः इति रूपं सिद्ध्यति इति। तदनन्तरं परशास्त्रापेक्षया नित्यशास्त्रस्य प्राबल्यं वर्तते। तत् तस्य उदाहरणं भवति तुदति। तत्र नित्यशास्त्रस्य कुतः प्राबल्यम् इति चेत् कृताकृतप्रसङ्गित्वात्
इति शास्त्रकारैः निर्णयः कृतः। तस्य उदाहरणम् इदानीं तुदति। तत्र तुदति इति तुदधातोः कर्तरि लटि प्रथमपुरुष एकवचने तिप्रत्यये तुद् ति इत्यवस्थायाम् अयं धातुः तुदादिगणे अस्ति। अतः तुदादित्वात् विकरणः शप्रत्ययः प्राप्नोति। तिप्रत्ययं निमित्तीकृत्य पुगन्तलघूपदस्य च इत्यनेन गुणश्च प्राप्नोति। तत्र पुगन्तलघूपदस्य इत्यनेन गुणे कृते अकृतेपि तुदादिभ्यश्चः इत्यनेन शप्रत्ययः प्राप्नोति। शप्रत्यये कृते तु शप्रत्ययस्य अपित् सार्वधातुकम् अपित् इत्यनेन ङित्वात् गुणः न प्राप्नोति। अतः कृताकृतप्रसङ्गित्वरूपं नित्यत्वं शप्रत्ययस्य अस्ति। अतः शप्रत्यये सति तुदति इति रूपं भवति। एवमेव रुणद्धि इत्यपि अस्य उदाहरणं भवितुमर्हति। परशास्त्रापेक्षया नित्यशास्त्रं प्रबलम् इति पूर्वमुक्तम्। इदानीं परशास्त्रापेक्षया अन्तरङ्गं शास्त्रं प्रबलम् इत्युच्यते। तत्र इदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः विचारसन्दर्भे तत्र आदौ अवतरणग्रन्थे नित्यादप्यन्तरङ्गं बलीयः अन्तरङ्गे बहिरङ्गस्य असिद्धत्वात् इति मूलकाराणां पङ्क्तिः अस्ति। तत्र नित्यादपि इति अपिशब्दात् अत्र परशास्त्रापेक्षयापि अन्तरङ्गशास्त्रस्य प्राबल्यं वर्तते इति मन्तव्यं। तत्र परशास्त्रापेक्षया अन्तरङ्गशास्त्रस्य प्राबल्ये किं बीजं किम् उदाहरणम् इति परिशीलयामश्चेत् उभये देवमनुष्याः इति अस्य उदाहरणं भवति। तत्र उभये इत्यत्र उभयशब्दस्य प्रथमा विभक्तौ बहुवचने जस् प्रत्यये उभय जस् इत्यवस्थायां प्रथमचरमतयाल्पार्थकतिपयने माश्च इति सूत्रेण जसि विकल्पेन सर्वनाम संज्ञा उक्ता। अतः विकल्पेन अत्र सर्वनाम संज्ञा प्राप्नोति। सर्वादीनि सर्वनामानि इति सूत्रेण अस्य सर्वादिगणे पाठात् नित्यं सर्वनाम संज्ञा प्राप्नोति। तदानीं विकल्पेन सर्वनाम संज्ञा संज्ञाविधायकं सूत्रं प्रथमचरमतयाल्पार्थिकतिपयनेमाश्च इति सूत्रं परमस्ति। अतः परत्वात् अत्र विकल्पेन सर्वनाम संज्ञा प्राप्नोति। परन्तु परत्वेन प्राप्तायाः संज्ञायाः अत्र जस् निमित्तकत्वेन बहिरङ्गं भवति। तदपेक्षया विभक्ति निरपेक्षत्वेन सर्वादीनि सर्वनामानि इति सूत्रेण विधीयमाना संज्ञा अन्तरङ्गा भवति। अतः अन्तरङ्गत्वात् अत्र नित्यैव सर्वनाम संज्ञा भवति। अतः उभये देवमनुष्याः इत्येव रूपं भवति। उभयाः देवमनुष्याः इति रूपं तु न भवति इति। एवं नित्यशास्त्रापेक्षया अन्तरङ्गशास्त्रस्य प्राबल्यं अनया परिभाषया बोध्यते। तस्य उदाहरणमस्ति ग्रामणिनी कुले इति। ग्रामणी इति शब्दः इदानीम् अत्र नपुंसकलिङ्गे अस्ति। तस्य प्रथम द्विवचने ग्रामणी औ इति स्थिते नपुंसकाच्च इत्यनेन सीभावे ग्रामणी ई इति स्थिते इदानीम् अत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः प्राप्नोति। इकोच विभक्तौ इत्यनेन नुमागमश्च प्राप्नोति। ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वः नुमागमे सति न भवति। नुमागमस्तु ह्रस्वे कृते अकृतेपि प्राप्नोति। अतः कृताकृतप्रसङ्गित्वरूपं नित्यत्वं नुमागमस्य अस्ति। तादृश नुमागम अपेक्षया इदानीं केवलं प्रातिपदिकस्यैव विधीयमानः ह्रस्वः अत्र अन्तरङ्गं भवति। अतः अन्तरङ्गत्वात् अत्र ह्रस्वः भवति। तदनन्तरं नुमागमे सति ग्रामणिनी इति रूपं सिद्ध्यति।
असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा इदानीम् अस्माकं पाठ्यांशः। तत्र असिद्धं बहिरङ्गम् अन्तरङ्गे इति त्रीणि पदानि सन्ति। न सिद्धम् असिद्धम् इति नैसमासः। तदनन्तरं बहिरङ्गम् इति प्रथमान्तं पदमस्ति, अन्तरङ्गे इति सप्तम्यन्तं पदमस्ति। अत्र सिद्धम् इत्यस्य निष्पन्नम् इत्यर्थः। न सिद्धम् असिद्धं, न निष्पन्नम् अनिष्पन्नम् इत्यर्थः। नाम शास्त्रं यद्यपि प्रवृत्तं तथापि अत्र शास्त्रं न प्रवृत्तम् इति मन्तव्यम् इति इयं परिभाषा बोधयति। अन्तरङ्गे इत्यत्र सप्तमी अस्ति, सप्तमी विषयसप्तमी अस्ति। तदेव विषयत्वं कर्तव्ये इत्यनेन बोध्यते। अत्र अन्तरङ्गे कर्तव्ये बहिरङ्गम् असिद्धम् अनिष्पन्नम् इव भवति इति परिभाषायाः सामान्यतः अर्थः वर्णनीयः। अत्र बहिरङ्गं नाम किम्, अन्तरङ्गं नाम किम् इति चेत् अत्र उच्यते अन्तर्भूतानि अंगानि निमित्तानि यस्य तत् अन्तरङ्गं, बहिर्भूतानि निमित्तानि यस्य तत् बहिरङ्गम् इति अन्तरङ्ग बहिरङ्ग शब्दौ उभावपि बहुव्रीहि समासः, उभयत्रापि बहुव्रीहि समासः। तत्र इदानीम् अन्तरङ्गे कर्तव्ये बहिरङ्गम् असिद्धं भवति, जातं बहिरङ्गम् असिद्धं भवति, कदाचित् समकालप्राप्तं बहिरङ्गमपि असिद्धं भवति इति परिभाषायाः अर्थवर्णनं कर्तव्यम्। इदानीं परिभाषायाः उदाहरणमेकं परिशीलयामः। अस्याः परिभाषायाः उदाहरणमस्ति रियति, धियति, पियति एतादृशानि उदाहरणानि भवन्ति। तत्र प्रथमतः रियति इति विषये वयं विचारयामः। रिगतौ इति धातुः अस्ति। अस्मात् कर्तरि लटि प्रथमपुरुष एकवचने तिप्रत्यये, परस्मैपदे तिप्रत्यये रि ति इत्यवस्थायाम् इदानीम् अयं धातुः तुदादिगणे अस्ति। तुदादित्वात् अत्र तुदादिभ्यः इत्यनेन शविकरणः। रि शकारस्य इत्संज्ञा रि आ ति इत्यवस्थायाम् इदानीम् अत्र प्रथमतः रि ति इत्यवस्थायाम् अत्र तिप्रत्ययनिमित्तीकृत्य रि इत्यस्य सार्वधातुकार्थातकयोः इत्यनेन गुणः प्राप्नोति। तदनन्तरं शप्रत्ययनिमित्तीकृत्य शप्रत्ययस्य सार्वधातुकत्वेन अपित् सार्वधातुकत्वेन सार्वधातुकम् अपित् इत्यनेन ङित्वात् अत्र गुणनिषेधः प्राप्नोति। गुणनिषेधश्चेत् तदानीम् अचिस्नुधातुब्रुवां योरियङो इत्यनेन इयङादेशः प्राप्नोति। एवञ्च तिप्रत्ययनिमित्तीकृत्य अत्र इदानीं गुणः भवति वा अथवा शप्रत्ययनिमित्तीकृत्य इयङ् भवति वा इति चेत् गुणशास्त्रस्य निमित्तमस्ति तिप्रत्ययः, इयङः निमित्तम् अस्ति शप्रत्ययः। अतः तिप्रत्यय सार्वधातुकतिप्रत्ययनिमित्तीकृत्य जायमान गुणापेक्षया शप्रत्ययनिमित्तीकृत्य जायमानः इयङादेशः घटकनिमित्तकत्वेन अन्तरङ्गः भवति। अतः अन्तरङ्गत्वात् अत्र इयङादेशः प्रवर्तते। इयङादेशे सति रि रिय् आ ति मेलने रियति इति रूपं भवति। एवमेव धियति इत्यत्र धिधातोः तुदादित्वात् शप्रत्यये धि आ ति इत्यवस्थायां तिप्रत्ययनिमित्तीकृत्य अत्र पुगन्तलघुपदस्य इत्यनेन गुणः भवति वा अथवा इयङ शप्रत्ययनिमित्तीकृत्य इयङादेशः भवति वा इति चेत् शप्रत्ययनिमित्तीकृत्य जायमानः इयङादेशः अन्तरङ्गः भवति। अतः अन्तरङ्गत्वात् इयङादेशे सति धियति इति रूपं भवति। एवमेव पियति इति रूपमपि
अस्याः परिभाषायाः उदाहरणत्वेन वयं वक्तुं शक्नुमः। अस्यां परिभाषायाम् अंतरंग बहिरंग इति पदद्वयमस्ति। तत्र अंतरंगं नाम पूर्वमेव उक्तम्, अंतर्भूतानि अंगानि निमित्तानि यस्य तत् अंतरंगं, बहिर्भूतानि अंगानि निमित्तानि यस्य तत् बहिरंगम् इति। अत्र अयमेकः विचारः कर्तव्यः। एकं शास्त्रं स्वीकृत्य इदं शास्त्रम् अंतरंगम् अथवा इदं शास्त्रं बहिरंगम् इति वा निश्चयेन वक्तुं न शक्यते। एतत् द्वयोः शास्त्रयोः तुलनां यदा कुर्मः तदानीम् एतत् शास्त्रापेक्षया अस्य शास्त्रस्य निमित्तं न्यूनमस्ति, घटकमस्ति। अस्य शास्त्र निमित्तापेक्षया अस्य शास्त्रस्य निमित्तम् अधिकमस्ति। अतः इदं सूत्रम् अस्य सूत्रापेक्षया अंतरंगं भवति, इदं सूत्रम् अस्य सूत्रापेक्षया बहिरंगं भवति इत्येवं रीत्या निर्णयः कर्तव्यः। सामान्यतः एकं शास्त्रं दृष्ट्वा इदं शास्त्रम् अंतरंगमेव, इदं शास्त्रं बहिरंगमेव इति निश्चेतुं न शक्यते। एकस्य शास्त्रस्य अपेक्षया एकं शास्त्रं बहिरंगं भवितुमर्हति, तदेव शास्त्रम् अन्यशास्त्रापेक्षया अंतरंगं भवितुमर्हति। अतः निश्चयेन इदं शास्त्रम् अंतरंगमेव, इदं शास्त्रं बहिरंगमेव इति वक्तुं न शक्यते। अत्र अग्रे लौकिकमपि एकम् उदाहरणं प्रदर्शयति। मनुष्योऽयं प्रातरुत्थाय प्रथमं स्वशरीरकार्याणि करोति, ततः सुहृदां ततः सम्बन्धिनाम् इत्येवं रीत्या अस्य अंतरंग बहिरंग भावस्य लौकिकत्वमपि परिभाषेन्दुशेखरकारः नागेशः प्रदर्शयति। अत्र एतादृश अर्थस्वीकारे किं प्रमाणम् इति वयं परिशीलयामश्चेत् अत्र खरमसानयोर्विसर्जनीयः इति सूत्रे भाष्ये भाष्यकारेण एवमुक्तं, प्रतिद्वन्द्विनौ एतौ अर्थौ कथं अंतरंगं कथं बहिरंगम् इति विचार्य सत्यंतरंगे बहिरंगं सति बहिरंगे अंतरंगम् इति अनयोः द्वयोः अवश्यं परस्परापेक्षत्वम् अस्ति इति भाष्यकारेण प्रदर्शितं। परिभाषायाम् अंगशब्दः अस्ति, अंगम् इति शब्दः अस्ति। अस्य शब्दस्य कः अर्थः इति चेत् यद्यपि अत्र शास्त्रे अंगम् इत्यनेन व्याकरणशास्त्रे यस्मात् प्रत्यय विधिस्तदादि प्रत्ययेऽङ्गम् इति सूत्रस्य स्मरणं भवति, परन्तु तादृशं न। अंगशब्देन शब्दरूपं निमित्तमेव ग्राह्यं, तेन अर्थनिमित्तकस्य वा संज्ञानिमित्तकस्य वा बहिरंगत्वं नास्ति इति ग्रन्थकर्तुः आशयः। अग्रे अर्थनिमित्तकस्य बहिरंगत्वं संज्ञानिमित्तकस्य बहिरंगत्वं च ग्रन्थकारेण निराक्रियते। अतः शब्दरूपं निमित्तमेव ग्राह्यम् इति ग्रन्थकर्तुः आशयः। अर्थनिमित्तकस्य बहिरंगत्वं नास्ति इत्यत्र किं भाष्यकारादीनां सम्मतिः अस्ति वा इति चेत् अस्ति। सूत्रकारस्यापि सम्मतिः अस्ति। तत्र सूत्रकारेण न तिसृ च तसृ इति सूत्रं प्रणीतं। तत् सूत्रमेव अत्र अर्थकृतस्य बहिरंगत्वं नास्ति इत्यत्र प्रमाणम् इति ग्रन्थकर्ता वदति। तत्र तेषाम् अयम् आशयः अस्ति। इदानीं तिसृणाम् इति रूपविषये त्रिशब्दस्य स्त्रीलिङ्गे षष्ठी बहुवचने आम् प्रत्यये त्रि आम् इति स्थिते इदानीं त्रेस्त्रयः इति सूत्रेण आमिपरे त्रिशब्दस्य त्रयादेशः उक्तः। एवमेव त्रिचतुरोस्त्रियां तिसृ च तसृ इति सूत्रेण स्त्रीलिङ्गे विद्यमान त्रिशब्दस्य तिस्रादेशः उक्तः। इदानीम् अत्र प्रथमतः वयं प्रक्रियां परिशीलयामश्चेत् अत्र स्त्रीलिङ्गे विद्यमानस्य अस्य त्रिशब्दस्य तिस्रादेशे सति तिसृ आम् इति स्थिते इदानीं
హ్రస్వనజ్జాపోనుటు ఇచ్చనేన ఆమః నుడాగమే తిసృ నామ్ इति स्थिते इदानीं नामी इत्यनेन दीर्घे प्राप्ते तद्वारणार्थं न तिसृ चतसृ एतयोः नामि दीर्घो न स्यात् इत्यनेन दीर्घः निषिद्धः। तदानीं रुवर्णान्नस्य णत्वं वाच्यम् इत्यनेन नत्वे सति तिसृणाम् इति रूपं भवति। यदि अर्धनिमित्तकस्य बहिरङ्गत्वं स्वीक्रियेत तदानीं त्रि आम् इत्यवस्थायां आमिपरे त्रयादेशः उक्तः। तिस्रादेशस्तु स्त्रीत्वरूप अर्थनिमित्तकत्वेन विहितः। अतः अन्तरङ्गत्वात् अन्तरङ्गत्वं त्रयादेशस्य अस्ति, स्त्रीत्वरूप अर्थनिमित्तकत्वेन बहिरङ्गत्वं तिस्रादेशस्य अस्ति। अतः अनया परिभाषया अन्तरङ्गत्वात् त्रयादेशे सति तदनन्तरं ह्रस्वनज्जापोनुटु इत्यनेन नुडागमे नामी इत्यनेन दीर्घे सति तदानीं त्रयादेशस्य स्थानिवद्भावेन त्रिशब्दत्वबुद्ध्या यदि तिस्रादेशः प्रवर्तते चेदपि इदानीं तिस्रादेशः प्रवर्तते चेदपि लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति न्यायेन पुनः तत्र नामीति दीर्घस्य प्राप्तेरेव अभावेन तत्र नामीति दीर्घवारणार्थं क्रियमाणं न तिसृ चतसृ इति निषेधः व्यर्थः। तद्व्यर्थीभूय एवं बोधयति अर्धनिमित्तकस्य बहिरङ्गत्वं नास्ति इति। अर्धनिमित्तकस्य बहिरङ्गत्वं नास्ति इति इदानीं स्वीकारात् अत्र प्रथमतः परत्वात् तिस्रादेशः प्रवर्तते। तिस्रादेशे सति इदानीं नामी ह्रस्वनज्जापोनुटि इति नुडागम अनन्तरं नामी इत्यनेन दीर्घे प्राप्ते तद्वारणार्थं न तिसृ चतसृ इति निषेधः स्वांसे चरितार्थः। अतः न तिसृ चतसृ इति सूत्रं वक्तुः सूत्रकारस्य आशयः कः इति चेत् अर्थनिमित्तकस्य बहिरङ्गत्वं नास्ति इति। एवं रीत्या इदानीं न तिसृ चतसृ इति निषेधः अर्थनिमित्तकस्य बहिरङ्गत्वं नास्ति इति प्रतिपाद्य अग्रे महाभाष्ये त्रयादेशे स्रन्तस्य प्रतिषेधो वक्तव्यः इति वार्तिककारेण एकं वार्तिकम् आरब्धं। तत्र तेषाम् अयम् आशयः तत्र तिसृणाम् इत्यत्र त्रयादेशे कर्तव्ये स्रन्तस्य स्थानिवद्भावप्रतिषेधः वक्तव्यः इति। स्रन्तः इत्यस्य सृ अन्ते यस्य सः स्रन्तः। स्रन्तः नाम तिसृ इति आदेशः। प्रथमतः त्रयादेशे कर्तव्ये स्रन्तस्य स्थानिवद्भावप्रतिषेधो वक्तव्यः इति वचनं कदा इति चेत् प्रथमतः त्रयादेशः कृतश्चेत् तदानीं त्रयादेशे प्रथमतः तिस्रादेशः कृतश्चेत् तिस्रादेशस्य पुनः त्रयादेशः कर्तुं भवान् उद्युक्तः भवति चेत् तदानीं स्रन्तस्य स्थानिवद्भावः तिस्रादेशस्य स्थानिवद्भावप्रतिषेधः वक्तव्यः इति। यदि प्रथमतः त्रयादेशः प्रवर्तते चेत् तदानीम् अस्य विचारस्य वार्तिकस्य अवसरः नास्ति। प्रथमतः तिस्रादेशः प्रवर्तते इति। यदि अर्थकृतस्य बहिरङ्गत्वम् अस्ति चेत् तिस्रादेशः प्रथमतः न प्रवर्तते एव तदानीं त्रयादेशे स्रन्तस्य प्रतिषेधो वक्तव्यः इति वार्तिकस्य अवसरः नास्ति इति। अत्र केचन एवं वदन्ति यद्यपि त्रयादेशे स्रन्तस्य प्रतिषेधो वक्तव्यः इति वार्तिकं भगवता भाष्यकारेण प्रत्याख्यातमेव, अतः प्रत्याख्यातं तादृशं वार्तिकं स्वीकृत्य अत्र अर्थकृतबहिरङ्गत्वं नास्ति इति कथं वक्तुं शक्यते इति चेत् यद्यपि इदं वार्तिकं भाष्यकारेण प्रत्याख्यातं, कथं वा भाष्यकारेण प्रत्याख्यातम् इति किञ्चित् परिशीलयामश्चेत् भाष्यकारेण अत्र सकृद्गतविप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायमाश्रित्य इदं वार्तिकं प्रत्याख्यातं। तत्र तेषामयमाशयः त्रि आम् इत्यवस्थायां त्रयस्त्रयः इत्यनेन त्रयादेशः प्राप्नोति, त्रिचतुरोस्त्रियां तिसृचतसृ इत्यनेन तिस्रादेशः प्राप्नोति। तदानीं परत्वात् अत्र तिस्रादेशः प्रवृत्तः। तदनन्तरं तिस्रादेशस्य स्थानिवद्भावेन त्रिशब्दत्वबुद्ध्या त्रयादेशे प्राप्ते सकृद्गतविप्रतिषेधे यद्बाधितं तद्बाधितमेव इति
न्यायमाश्रित्य वार्तिकमिदं प्रत्याख्यातं। यदि अर्थकृतं बहिरङ्गत्वं भाष्यकारसम्मतं स्यात् तदानीं भाष्यकारः सकृद्गतिन्यायमाश्रित्य कुतः इदं वार्तिकं प्रत्याख्यानं करिष्यति? एतद् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषां स्वीकृत्यैव तत्र प्रत्याख्यानं भगवता कर्तुं शक्यते। अतः अनेन ज्ञायते अर्थकृतस्य बहिरङ्गत्वं सुतरां नास्ति इति। अत्र अर्थकृतबहिरङ्गत्वस्य अस्वीकारादेव गौधेरः इति रूपं सिद्ध्यति। तत्र गोधायाः अपत्यम् इत्यर्थे गोधायाः ढक् इति सूत्रेण षष्ट्यन्तात् गोधाशब्दात् ढक् प्रत्ययः। ढक् प्रत्यये ककारस्य इत्संज्ञायाम् अयं कित् भवति। किति च इत्यनेन आदिवृद्धिः भवति। तदानीं गौधा ढक् इति ढ इति स्थिते इदानीं ढकारस्य आयने ईनि यः पठगच घां प्रत्ययादीनाम् इति सूत्रेण अत्र ढकारस्य ए आदेशः। ए आदेशे सति गौधा एय् र इति स्थिते इदानीं यकारस्य लोपोव्योर्वलि इत्यनेन लोपे सति गोधा ए र इति स्थिते यस्येति च इत्यनेन आकारस्य लोपे गौधु ए र गौधेर। इदानीं तद्धितान्तत्वेन प्रातिपदिकसंज्ञायां गौधेरः इति रूपं भवति। अत्र यदि अर्थनिमित्तकस्य बहिरङ्गत्वं स्वीक्रियेत तदानीम् इदानीं गोधा ए आदेश अनन्तरं गोधा एय् र इति स्थिते अत्र ए आदेशस्य बहिरङ्गत्वम् अस्ति। लोपोयोर्वलि इति यलोपस्य अन्तरङ्गत्वम् अस्ति। यलोपे केवलं वल् रूपमेव अपेक्षितं। आयनेयिनः फटकजिगां प्रत्ययादीनाम् इति सूत्रस्य तावत् अङ्गसंज्ञा प्रत्ययसंज्ञा एतेषाम् अपेक्षा अस्ति। अतः अन्तरङ्गत्वात् अत्र ये आदेशे सति अन्तरङ्गत्वे अन्तरङ्गे वलोपे कर्तव्ये बहिरङ्गस्य बहिर्भूत प्रत्ययादिसंज्ञापेक्षत्वेन अत्र ए आदेशः बहिरङ्गः भवति। बहिरङ्गत्वात् अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य ए आदेशस्य असिद्धत्वे तत्र लोपोव्योर्वलि इत्यनेन लोपः न स्यात्। लोपः न भवति चेत् तदानीं गौधेरः इति रूपं न सिद्ध्यति। अतः गौधेरः इति रूपम् अपि रूपसिद्धिरपि अर्थकृतबहिरङ्गत्वस्य अनाश्रयणे अत्र कारणं भवति। एवमेव पचेत् इति रूपसिद्धिरपि अत्र प्रयोजनं। पचेत् इति डुपचष्पाके इति धातोः परस्मैपदे विधिलिङि प्रथमपुरुष एकवचने तिप्रत्यये इतश्च इत्यनेन इकारलोपे पच त इति स्थिते यासुट् परस्मैपदेषु उदात्तोङ्गिच्च इत्यनेन यासुडागमे कर्तरि शपु इत्यनेन विकरणः शप्रत्ययः। शप्रत्यये पच यास् तु सुट्तिथोः इत्यनेन सुडागमे पच यास् सु तु इति स्थिते द्वयोः सकारयोः लिङ्गस्सलोपो अनन्त्यस्य इत्यनेन सलोपे तदनन्तरम् अतोयेयः इति सूत्रेण या इत्यस्य अतः परस्य सार्वधातुकावयवस्य या इत्यस्य ई स्यात् इत्यनेन इयादेशे गुणे पचेय् तु इति स्थिते इदानीम् अत्र लोपोयोर्वलि सूत्रेण यकारस्य लोपे सति पचेत् इति रूपं भवति। अत्रापि इदानीं लोपोयोर्वलि इत्यनेन यकारस्य लोपे कर्तव्ये यादेशस्य असिद्धत्वे सति बहिरङ्गत्वेन असिद्धत्वे सति लोपोव्योर्वलि इत्यनेन यकारलोपः अत्र न भवेत्। तथा सति पचेत् इति रूपं न सिद्ध्यति। अतः अनेनापि ज्ञायते अर्थकृतबहिरङ्गत्वम् अत्र न स्वीकृतम् इति। इको एणचि इति सूत्रेपि तदन्तविधिः येन विधिस्तदन्तस्य इति सूत्रे भाष्यकारेण उक्तम्। एषा एका विचित्रा कल्पना अस्ति। यद्यपि इदानीन्तन इको एणचि इति सूत्रस्य
तादृशः अर्थः नास्ति, परन्तु भाष्यकारेण एषोपि कश्चित् विशिष्टः विचारः कृतः। तत्र एवमस्ति, इको एणचि इत्यत्र इकः एण् अचि इति त्रिपदात्मकं सूत्रमस्ति। तत्र इकः इत्यत्र तदन्तविधिं स्वीकृत्य इगन्तस्य इति, एणः इत्यत्र तदन्तविधिं स्वीकृत्य एणन्तः आदेशः भवति। अचि इत्यत्र एणविधिस्तदन्तस्य इत्यनेन तदन्तविधिः प्राप्नोति, तदन्तविधिं बाधित्वा तदपवादभूततया अत्र यस्मिन् विधिस्तदादावल् ग्रहणे इति परिभाषया तदादिविधिः स्वीकृतः। एवञ्च सूत्रार्थः एवं फलति, इगन्तस्य स्थाने यणन्तः आदेशः भवति अजादौ शब्दे परे इति सूत्रार्थः भवति। तथा चेत् श्योनः इत्यत्र एवं रीत्या अर्थस्वीकारे श्योनः इत्यत्र दोषः भवति इति भाष्यकारेण प्रदर्शितं। तत्र इत्थं श्योनः इत्यत्र शिवुधातोः न प्रत्ययः, न प्रत्यये स्थिते शिवु न इति स्थिते इदानीं वकारस्य छ्वोश्चूडनुनासिके च इत्यनेन सतुक्कस्य छस्य वस्य च क्रमात् श ऊट् एतावादेषु स्तः अनुनासिके क्वौ जलादौ च ङिति इति सूत्रेण अनुनासिक नकारपरकत्वात् अत्र सी इत्यस्य ऊठ् आदेशे सति सी ऊ न इति स्थिते इदानीं तदनन्तरं वास्तवरीत्या इदानीं यणादेशे सति स्यू तदनन्तरं सार्वधातुकार्थातुकयोः इच्छनेन गुणे सति श्योनः इति रूपं भवति। इदानीम् इको एणचि इत्यत्र तदन्तविधिस्वीकारे तत्र सी उ न इत्यवस्थायाम् इको एणचि इत्यत्र तदन्तविधिस्वीकारात् ऊनशब्दमाश्रित्य यणादेशः प्राप्नोति, न शब्दमाश्रित्य गुणः प्राप्नोति इत्युक्तम्। तत्र ऊनशब्दस्य अपेक्षा अस्ति इदानीम् इको एणचि इत्यनेन यणादेशः कर्तव्यः चेत्, केवलं न शब्दस्यैव अपेक्षा अस्ति गुणे कर्तव्ये, अतः अन्तरङ्गत्वात् अत्र गुणः प्राप्नोति इति भाष्यकारेण उक्तम्। अनेन किं ज्ञायते इति चेत् तत्र सप्तम्याद्यन्ततया उपात्तशब्दस्वरूपस्यैव अत्र ग्रहणम् इति भाष्यकारस्य आशयः। इदं भाष्यं स्वीकृत्य कैयटेन अन्यथा व्याख्यानं कृतं, तच्च व्याख्यानं न युज्यते इति अग्रे विवरणं दीयते। श्योनः इति रूपविषये कैयटस्य अयम् आशयः अस्ति। तत्र वस्तुतः भाष्यकारेण इको एणचि यणादेशस्य अनन्तरं गुणस्य च विचारः कृतः, परन्तु कैयटस्तावत् तत्र ततः पूर्वतिनीम् अवस्थां स्वीकृत्य तत्र एवं तत्र व्याख्यानं कृतं। शिवधातोः औणादिकः न प्रत्ययः, औणादिके न प्रत्यये सति शिवु न इति स्थिते इदानीं तत्र पुगन्तलघूपदस्य च इच्छनेन पुगन्तस्य लघूपदस्य च अङ्गस्य इकः गुणः स्यात् सार्वधातुकार्थातुकयोः इच्छनेन गुणः प्राप्नोति। अनन्तरं लोपोव्योर्वलि इति सूत्रेण वल्परकत्वात् लोपः प्राप्नोति। छ्वोश्चूडनुनासिके च इच्छनेन ऊट् च प्राप्नोति। एवं रीत्या त्रीणि कार्याणि अत्र प्राप्नुवन्ति। तत्र यदि लोपः प्रवर्तते चेत् तदानीं सर्वत्र एवमेव लोपः भवति चेत् तदानीम् ऊट् शास्त्रं सुतरां निरवकाशं भवति, ऊट् शास्त्रस्य कुत्रापि अवकाशः एव न भवति। अतः अत्र अपवादत्वात् वलोपं बाधते ऊट्, गुणं तु अन्तरङ्गत्वात् बाधते। कारणं गुणः पुगन्तलघूपदस्य च इति सूत्रेण प्राप्नोति। तस्मिन् सूत्रे तत्र एवमस्ति, इक् लघ्वीम् उपधाम् आर्धधातुकं प्रत्ययं निमित्तीकृत्य गुणः प्राप्नोति। तत्र सूत्रार्थः एवमस्ति, पुगन्तस्य लघूपदस्य च अङ्गस्य इकः गुणः स्यात् सार्वधातुकार्धातुकयोः इत्यस्ति। अतः गुणशास्त्रार्थम् एतावत्यः
संज्ञाः प्रायः पञ्चसंज्ञाः अपेक्षिताः सन्ति। ऊठस्तु अन्तरङ्गत्वम् ऊठे अन्तरङ्गत्वम् अस्ति। तत्र कारणम् ऊठः केवलं वकारान्तम् अङ्गम् अनुनासिकादिं प्रत्ययं निमित्तीकृत्य प्राप्नोति। अतः ऊठः तिस्रः संज्ञाः अपेक्षिताः सन्ति, गुणस्य पञ्चसंज्ञाः अपेक्षिताः सन्ति। अतः अन्तरङ्गत्वात् अत्र गुणः प्रवर्तते। गुणः प्रवर्तते चेत् इदानीं श्योनः इति रूपं तत्र ऊषि ऊ न इति स्थिते इदानीं यणादेशे सति स्यु तदनन्तरं गुणे सति श्योनः इति रूपं न सिद्ध्यति इति। वस्तुतः एवं रूपं परन्तु तथा न सिद्ध्यति इति। तत्र कैयटस्य यद् व्याख्यानमस्ति तच्च व्याख्यानम् असङ्गतम् इति ग्रन्थकारः वदति। कैयटाशय निराकरणं तत्र कैयटेन कुत्र व्याख्यानं कृतम् इति चेत् शिवु न इत्यवस्थायां तत्र गुणशास्त्रं प्राप्नोति, ऊट्शास्त्रं प्राप्नोति, तदनन्तरं गुणः प्राप्नोति इति वलोपशास्त्रं प्राप्नोति इति त्रयाणां तत्र विचारः कैयटेन कृतः। वस्तुतः भाष्यकारेण कुत्र विचारः कृतः इति वयं किञ्चित् परिशीलयामश्चेत् वो न शब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः इति यदा ऊट् कृतं तदनन्तरमेव भाष्यकारेण विचारः कृतः। ऊठः पूर्वम् ऊठः विचारः भाष्यकारेण न कृतः, तत्रापि विचारः कैयटेन कृतः। अयञ्च विचारः भाष्यकृता अकृतत्वात् अत्र कैयटग्रन्थः तथा प्रमाणभूतः नास्ति इति ग्रन्थकर्तुः आशयः। वस्तुतः कैयटोक्तरीत्या वयं परिशीलयामश्चेत् तत्र तदन्तविधिपक्षेपि इको एणचि इत्यत्र तदन्तविधिपक्षेपि गुणार्थं गुणाय एतानि अपेक्षितान्येव अङ्गम् इक् लघु उपधा आर्धधातुकम्। अतः तत्र पञ्च अपेक्षिताः सन्ति। यणादेशस्य केवलम् इक् एण् अच् इति तिस्रः एव संज्ञाः अपेक्षिताः। तर्हि यदि कैयटोक्तः विचारः यदि भाष्यसम्मतश्चेत् तदानीं भाष्यकारः कथं ओणशब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः अतः गुणः अन्तरङ्गः इति कथं वदति? गुणस्य बहिरङ्गत्वमेव भाष्यकारेण वक्तव्यं, तथा भाष्यकारेण विचारः न कृतः। अतः एतत् सर्वं कैयटः स्वयं विचिन्त्य कृतवान्। अतः भाष्य अनुग्रहः अत्र नास्ति इति ग्रन्थकर्तुः नागेशस्य आशयः। अत्र यदि भाष्यकारस्य तादृशं चिन्तनं स्यात् तदानीम् असिद्धं बह्वपेक्षमल्पापेक्षे इत्येव वदेत्। यद्यपि प्राचीनानां परिभाषा एषा अस्ति असिद्धं बहिरङ्गम् अन्तरङ्गे इति, तथापि भाष्यकारस्य यदि एतादृशं चिन्तनम् अभविष्यत् तर्हि भाष्यकारः असिद्धं बह्वपेक्षम् अल्पापेक्षे इत्येव उक्त्वा तत्र बह्वपेक्षत्वं गुणस्य अस्ति, अल्पापेक्षत्वं यणादेशस्य अस्ति इति। तथा चेत् इदानीम् इको एणचि इत्यत्र तदन्तविधिस्वीकारेपि दोषः नास्ति वा इति भाति। अतः कैयटोक्तविचारः सुतराम् अयुक्तः। पुनः भाष्यकारः ऊठ् विषये सुतरां चर्चामेव न कृतवान् खलु। तादृशेषु विषयेषु चर्चां कृत्वा स्वीयम् आशयं भाष्यकारस्य सम्मतमस्ति इति प्रदर्शनं किं समञ्जसं वा? यदि तादृशं चिन्तनं भाष्यकारस्य अभविष्यत् तर्हि भाष्यकारः प्रथमतः गुणवूठोः विषये विचारं कृत्वा तद्विषयकविचारमेव तत्र ग्रन्थेषु स्यात्। अतः तथा अकरणेन अत्र विषये भाष्यकारस्य सम्मतिः नास्ति। अतः
अर्थकृतस्य बहिरङ्गत्वं वा संज्ञाकृतस्य बहिरङ्गत्वं वा नास्ति इत्येव ग्रन्थकर्तुः आशयः।